ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्सजां चन्दां हिरण्यमीं लक्ष्मीं जातवेदोपमावह तां मावह जातवेदो लक्ष्मीं मनोगामिनीं यस्यां हिरण्यमिन्देजं गामश्वं पुरुषाणहम् अश्वपूर्वां प्रथमध्यां मस्तिनादप्रबोधिनीं कांसोऽस्तं तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहो बह्वे श्रियो ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः मानशृण्वन्नोतिभिस्सीदसादनं श्रीवक्रतुण्डविद्महे एकदन्ताय धीमहि तन्नो दन्तिं प्रचोदयातु। हरिद्रा गणपते विघ्नगणपते महागणाधिपते शुद्धोदकस्नानं समर्पयामि। आपो इष्टां यो भुवहस्तानभूज्वेदतातनमहेरणाय चक्षते यो वश्यवतमोरथः तस्य पाशनः उशतीरीमात्रः तस्मत्तरङ्गमावो यश्यग्दिन आपो जलदाजनः शुद्धोदकस्नानं समर्पयामि। आपो इष्टां यो भुवहस्तानभूज्वेदतातनमहेरणाय चक्षते यो वश्यवतमोरथः तस्य पाशनः उशतीरीमात्रः तस्मत्तरङ्गमावो यश्यग्दिन आपो जलदाजनः शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानन्तरस्य गंगा समेतस्य शुद्धोदकस्नानं समर्पयामि। ओम हर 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 महादेव शंभो शंकर श्री सांब शिव परमेश्वर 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 परमेश्वराय नमो नमः। इति प्रातःकालः शुद्धोदकस्नानं समर्पयामि। ओम सहस्रशीर्षा पुरुषः सहस्रपातुः स भूमिं विश्वतोर्त्य अत्यविष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्चतव्यो यदन्नेनातिरोहति एतावानस्य हिमामृतस्य पादो पुरुषस्य। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो अस्त्रुद्रगोपेभ्यः। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो अस्त्रुद्रगोपेभ्यः। ईशान सर्वविद्यानाम् ईशान सर्वभूतानां ब्रह्मादिपतिर्शिवो मे अस्तु सदा शिवो। त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारिहमिह वन्दनातो मृत्योर्मुक्षीमहामृतातो भस्मधारण अभिषेक शुद्धोदकस्नानं समर्पयामि। ओम त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारिहमिह वन्दनातो मृत्योर्मुक्षीमहामृतातो भस्मधारण शुद्धोदकस्नानं समर्पयामि। इति बाणलिंग भस्मधारण शुद्धोदकस्नानं समर्पयामि। पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय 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 विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि। ओम गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशिनीं ईश्वरीं सर्वभूतानां तामिहो भक्ते श्री गन्धस्य शुद्धोदकस्नानं समर्पयामि। गन्धस्य शुद्धोदकस्नानं समर्पयामि। सांब शिव सदाशिव परमेश्वर परमेश्वर ग्रहबलसिद्धिर्जनः। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यो उतोत इषवे नमः। यात एतस्योतमाश्वं बभूवते तनुः शिवा शर्व्याय तनोरोरा रुद्रा घोरा पापकाशिनी। ओम अघोरेभ्यो दघोरेभ्यो सर्वेभ्यः अस्त्रुद्ररूपेभ्यः। ओम गंगा स्नान समेतस्य प्रातःकाल शुद्धोदकस्नानं समर्पयामि। नारिकेल शुद्धोदकस्नानं समर्पयामि। सांब शिव सदाशिव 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 अनुग्रहबलसिद्ध्यति शुद्धोदकस्नानं समर्पयामि। ओम नमो भगवते रुद्राय तत्पुरुष
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ ईशान सर्वविद्यानाम् ईशान सर्वभूतानां ब्रह्माधिपतिर्शिवो मे अस्तु सदा शिवो। ॐ नमः शिवाय च। नमस्ते रुद्रमन्यवभूतो दशवे नमः याते तस्वतमाश्वं बभूवते तमो शिवाशरभ्याय रुद्राय तनोरघोरा पापकाशिनी याते शतश्वतमाबभुः शिवाशरभ्याय रुद्राय तनोरघोरा पापकाशिनी गन्धद्वारां दुरादर्शां नृत्यपुष्टां करीशिनीं ईश्वरीं सर्वभूतानां तामिह वक्वे श्रियं गन्धस्वरङ्कराद्धरतिलकधारणदेवतायै नमः। तिलकं धारयातु। ॐ नमः शिवाय च शिवाय च नमः। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। तत्पुरुषाय महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। क्षीराभिषेकशुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि क्षीराभिषेकशुद्धोदकस्नानं समर्पयामि। ॐ अघोरेभ्यो दघोरेभ्यः सर्वेभ्यो सर्वेभ्यो अस्त्रुद्ररूपेभ्यः ईशान सर्वविद्यानाम् ईशान सर्वभूतानां ब्रह्माधिपतिर्शिवो मे अस्तु सदा। नमस्ते रुद्रमन्यवभूतो दैशवे नमः याते तस्वतमापुं शिवाशरभ्या रुद्राय तनोरघोरा पापकाशिनीः शिवानसरुद्राय रुद्राय याते तस्वतमाशुं बभूवते तमः। ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो अस्त्रुद्ररूपेभ्यः सर्वविद्यानाम् ईशान सर्वभूतानां ब्रह्माधिपतिर्शिवो मे अस्तु सदा शिवो। इति पञ्चामृतस्नानशुद्धोदकस्नानं समर्पयामि।